मात्ररूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दुर्गारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्रीपीठे सुरभुजे श्रीमगदाहस्ते महालक्ष्मी नमोस्तुते। ओं हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोऽम्बावः ताम आवः जातवेदो लक्ष्मीमरपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वामृतमध्यां हस्तिनाथ प्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मा देवी सुतां कांसोऽस्मितां हिरण्यप्राकारां मात्राञ्जलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रियं चन्द्रां प्रभासां विशसाज्जलन्तीं श्रियं लोके देवजिष्ठामुदारां तां पद्मनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेण स्थितां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधिबिल्वः तस्य फलानि तपसारदन्तभायान्तरायाश्च वाक्या अलक्ष्मीः उपैतमान् देवसखः कीर्तिश्च मृणासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुग्धिं ददातु मे क्षत्रपासाम्बलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतमसमृद्धिं च सर्वान् निन्दतमेकुलात् गन्धद्वारां द्रादृशान्तपुष्टाङ्गरीष्णैः ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियं श्रीर्मे भजतु लक्ष्मीर्मे नश्यतु मनसक्काममाकोतिं वाचः सत्यमसीमहि पशूनागुं रूपमन्नस्मै श्रेयश्रयतां विशः कर्तमेन प्रिया भूता मयि सम्भवकीर्तमा श्रियं वासे मे कुले मातरं पद्ममारणीम् आपस्त्रजन्तस्तिग्धानि चिक्लेदपसमे गृहे वसुदेवीर्मातरं श्रियं वासे मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोऽम्बावः आर्द्रां विकिरणीं विष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोऽम्बावः ताम् आपः जातवेदो लक्ष्मीं परमगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योष्मान् विन्देयं पुरुषानहं महादेव्यै च विद्महे विष्णुपत्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। श्रीचक्रराजमया श्रीमत्त्रिपुरसुन्दरी श्रीशिवाशिवशक्त्यैक्यरूपिणी ललिताम्बिका।